क्रोधीनामः संवत्सरे दक्षिणाय ओम गणानाहं सा गणपतिं भवामहे कविं कवीनावमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा आनसृण्वन्नोदभिस्तिसम् व्याघ्रगोत्रोद्भस्तासि विष्णुदेवर्माणामर्यस्तातद्धर्मवज्ञाः आसिकुसुधादेवशर्माणामर्यस्ताः तुङ्गत्वेनासपुत्रगता प्रतिग्देवर्माणामर्यस्ता देवन्किशोरदेवर्माणामर्यस्ताः सपुत्रकस्याः किमेजमादया देवशर्माणामर्यस्ताः देवर्माणामर्यस्ताः श्रीमान् सुब्रहायमानस्तेमानोजना व्याघ्रगोत्रोद्भस्ता विष्णुदेवर्माणामर्यस्ता राष्ट्र गवर्नर विष्णुदेवर्मा गारू విద్యాశాఖ ప్రిన్సిపల్ సెక్రటరీ వెంకటేశ్వర గారు మరియు గవర్నర్ గారి సెక్రటరీ కూడా అతనే వినాయకుడి దగ్గర వచ్చి పూజ చేస్తున్నారు. వారికి హైదరాబాద్ గణేష్ ఉత్సవ కమిటీ తరఫున మా ఎమ్మెల్యే గారు అయినటువంటి దానం నాగేందర్ గారి తరఫున శుభాకాంక్షలు ధన్యవాదాలు తెలియజేస్తున్నాను. इदं बलं मनोरथा बलद्रवोद्रवमहे कविं कवीनामुपस्रवस्तमो ज्येष्ठराजं ब्रह्मणस्पदा आनसृण्वन्नोदभिस्तिसम् ओम गणपतये नमः ज्ञातं भरनेर्याभराविस्वाहास्तवस्मने सहस्रदे प्रसोदानामिन्द्रमदेवयः इदं बलं मनोरथा बलद्रवोद्रवमहेवेदाः ओम शांति शांति शांतिः सन्ना मित्र समरणः सन्ना भवत्यः सन्ना बिन्दुः ब्रह्मणे नमे ब्रह्मणे नमस्य वायो ब्रह्मासे तमेवत्यं ब्रह्मवदिष्यामि अदं वदिष्यामि सत्यं वदिष्यामि तन्भावद अवधत्तारम् अवधोदारम् अवधोक्तारम् अवधातारम् शान्तिः गणाधिपते नमः शुद्धकाराणाय रामनामे अवस्रादरान्यर्सावदेनो मङ्गलनीराजनः अनन्दावर्तमेन हरिज्ञात्यस्थानार्गादर्पदाः वरुणादारीन्द्रव्यामे अलङ्कारार्थमे अक्षरां दर्पयामि हरिद्रादुनादि भूमावयामि परिमलद्रव्याणि समर्पयामि अलास्मै पूजयामि ऐरभवानाय समर्पयामि महागणाधिपति देवता राजाधिराजाय प्रसन्नाय निरेणपावयामि श्रवणाय क्रमहेतमेकाभान् कापकापाय मह्यः कामेश्वरो वै श्रवणोऽसात् कुबेराय वै श्रवणाय महाराजाय नमः ओम स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्ठ्यं राज्यं महाराज्यमाधिपत्यमयः आशीर्वदनं कुर्यात् सम्राजं जपराजं जावित्रे मङ्गलं गणनाथाय मङ्गलं वरदो नभे मङ्गलं विघ्नराजाय विघ्नहस्रहेतृमङ्गलम् हिरण्यपात्रं मदोः पूर्णं ददाति अदं योधमेदि एकदा ब्रह्मण उपहरति एकदैव यजमानाय तेजो दधाति महागणाधिपतये नमः कर्पूरमङ्गलनीराजनं दर्शयामि मंगलं कौशलेन्द्राय गणनाथाय मंगलं मंगलं विघ्नराजाय विघ्नहस्तेन्द्रमङ्गलाधिपतये नमः कर्पूरमङ्गलनीराजनं दर्शयामि तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् मन्त्रपुष्पं समर्पयामि नमस्करोमि नमस्कारं समर्पयामि कृतेनाभृताम्बरीयं तस्मै ब्रह्मज ब्रह्मज आयक्यर्थं प्रजां ददः भागधेयै नैवैनं प्रणयति ब्राह्मणार्षयमुद्धरेत् ब्राह्मणोऽपि सर्वा देवताः सर्वाभिरेवैनो देवताभिरुद्ध
समुद्धरति यावदेर्वे देवतास्ताः सर्वा वेदविधिब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्यादिवेदिवे नमस्कुर्यान्न